सों वर्षेकमरे श्रवणकृतात् शिवस्तोत्र ॐ नमः शिवाय भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं रुषारुढाय भीमाय व्याघ्रच्माम्बराय च पशूनां पतयितुभ्यं गौरीकान्ताय मङ्गलं भस्मद्धुलितदेहाय व्यालयज्ञपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मङ्गलं सद्वजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं तद्वै शम्भर्यः कीर्तयद्दिने तस्य मृत्युभयन्नास्ति रोगपीडा वयं तथा